शिवशक्त्या युक्तो यदि भवति शक्तप्रभवितुम् न चेदेवं देवेन कुशलस्पन्दितुमपि अतस्त्वामाराध्यं हरिहरिविरञ्चादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति तनीयांसुं पांसुं तव चरणपङ्गेरुहभवम् विरिञ्चिः सञ्चिन्मन्दिरचयति लोकानविकलम् वहत्येनं शौरि कथमपि सहस्रेण शिरसाम् हरसंशुद्ध्यैनं भजति वसिदो दूरनविधिम् सुधा सिन्धोर्मध्ये सुरभिटपि वाटी परिवृते मणिद्वीपे नीपोपवनवति चिन्तामणिगृहे शिवाकारे वञ्चे परमशिवपर्यङ्गनिलयां भजन्ति त्वां धन्या कदिचन चिदानन्दलहरीं त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुरयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्च प्रभृतयः यदा लोकोत्सुक्यादमयगना यान्ति मनसः तपोभिः दुष्प्रापम् अपि गिरीश सायुज्य पदवीं प्रदीपज्वालाभिः दिवसकर नीराजन विधिः सुधासूते छन्दोपगजगवैगघ्यरचना स्वकीयैरम्बोभिः सलिलनिधि सौहित्यकरणं त्वदीयाभिः वाग्भिस्तव जननि वाचां स्तुतिरियम्